ॐ जाटावेदसे सुनवां सोमं मराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितातज्ञग्निः तामग्निवर्णान् तपसाक ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवी शरणमहं प्रपद्ये। सुतरसि तरसे नमः। अग्ने स्वं पारया नव्योऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुला न उर्वी भवा तोकाय तनयाय संयोहा विश्वानि नो दुर्गः जातवेदः सिन्धूननाव दुरीतान् पर्षि। अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविता तनूनाम् पृतनाजिंसन्हि कुमानुगो अर्रोऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा क्षेमकरीणि तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्वा। प्रत्नोषि कमीड्यो अध्वरेषु सनाच होता नव्यश्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्वा। गोभिर्जुषुट्टमय्यजो निषिक्तं तवीन्द्र विष्णोरनुसञ्चरेम् नाकस्य पृष्ठमभिसंवसानो वैष्णवीलो इहमादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। ॐ जाटावेदसे सुनवां सोमं मराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितातज्ञग्निः तामग्निवर्णान् तपसाक ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवी शरणमहं प्रपद्ये। सुतरसि तरसे नमः। अग्ने स्वं पारया नव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुलान उर्वी भवा तोकाय तनयाय संयोहा विश्वानिनो दुर्गः जातवेदः सिन्धूननाव दुरीतान् पर्षि। अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविता तनूनाम् पृतनाजिंसन्हि कुमानुगो अर्रोऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा क्षेमकरीणि तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्वा। प्रत्नोषि कमीड्यो अध्वरेषु सनाच होता नव्यश्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्वा। गोभिर्जुषुट्टमय्यजो निषिक्तं तवीन्द्र विष्णोरनुसञ्चरे नाकस्य पृष्ठमभिसंवसानो वैष्णवीलो इहमादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। ॐ जाटावेदसे सुनवां सोमं मराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितातज्ञग्निः तामग्निवर्णान् तपसाकज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवी शरणमः प्रपद्ये सुतरसि तरसे नमः। अग्ने स्वं पारया नव्योऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुलान उर्वी भवा तोकाय तनयाय संयोहा विश्वानिनो दुर्गः जातवेदः सिन्धूननाव दुरीतान् पर्षि। अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविता। बोध्यविता तनूनाम्। पृतनाजिंसन्हि कुमानुगो अर्रोऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा क्षेमकरीणि तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व। प्रतनोषि कमीड्यो अध्वरेषु सनाच होता नव्यश्च सत्सि स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व। गोभिर्जुषुष्टमय्यजो निषिक्तं तवेन्द्र विष्णोरनुसञ्चरे। नाकस्य पृष्ठमभिसंवसानो वैष्णवीलो इहमादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। ॐ जाटावेदसे सुनवां सोमं मराति यतो निदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितातज्ञग्निः। तामग्निवर्णान् तपसाक ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवी शरणमः प्रपद्ये। सुतरसि तरसे नमः। अग्ने स्वं पारया नव्योऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुला नौर्वी भवा तोकायतनयाय संयोहा। विश्वानिनो दुर्गः जातवेदः सिन्धूननाव दुरीतान् पर्षि। अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविता तनूनाम्। पृतनाजिंसन्हि कुमानुगो अर्रोऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा क्षेमकरीणि तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व। प्रतनोषि कमीड्यो अध्वरेषु सनाच होता नव्यश्च सत्सि स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यं शसो भगमायजस्वा। गोभिर्जुषुट्टमय्यजो निषिक्तं तवीन्द्र विष्णोरनुसञ्चरे। नाकस्य पृष्ठमभिसंवसानो वैष्णवीलो इहमादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। ॐ जाटावेदसे सुनवां सोमं मराति यतो निदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितातज्ञग्निः। तामग्निवर्णान् तपसाक ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवी शरणमहाप्रपद्ये। सुतरसि तरसे नमः। अग्ने स्वं पारया नव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुला नौर्वी भवा तोकायतनयाय संयोहा। विश्वानिनो दुर्गः जातवेदः सिन्धूननाव दुरीतान् पर्षि। अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविता तनूनाम्। प्रीतनाजिंसन्हि कुमानुगो अर्रो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा क्षेमकरीणि तनुवं विप्रयस्वास्मव्यं शसो भगमायजस्वा। प्रत्नोषि कमीड्यो अद्वरेषु सनाच होता नव्यश्च सत्सि। स्वाञ्चाग्ने तनुवं विप्रयस्वास्मव्यं शसो भगमायजस्वा। गोभिर्जुषुट्टमय्यजो निषिक्तं तवीन्द्र विष्णोरनुसञ्चरे। नाकस्य पृष्ठमभिसंवसानो वैष्णवीलो इहमादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्तिः। शान्तिः शान्तिः। ॐ जाटावेदसे सुनवां सोमं मराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितातज्ञग्निः तामग्निवर्णान् तपसाक ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवी शरणमः प्रपद्ये सुतरसि तरसे नमः। अग्ने स्वं पारया नव्योऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुला नौर्वी भवा तोकायतनयाय संयोहा विश्वानिनो दुर्गः जातवेदः सिन्धूननाव दुरीतान् पर्षि अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविता तनूनाम् पृतनाजिंसन्हि कुमानुगो अर्रोऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा क्षेमकरीणि तनुवं विप्रयस्वास्मव्यं च सौभगमायजस्वा प्रत्नोषि कमीड्यो अध्वरेषु सनाच होता नव्यश्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मव्यं च सौभगमायजस्वा। गोभिर्जुषुट्टमय्यजो निषिक्तं तवीन्द्र विष्णोरनुसञ्चरे नाकस्य पृष्ठमभिसंवसानो वैष्णवीलो इहमादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। ॐ जाटावेदसे सुनवां सोमं मराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितातज्ञग्निः तामग्निवर्णान् तपसाक ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवी शरणमः प्रपद्ये। सुतरसि तरसे नमः। अग्ने त्वं पारया नव्योऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुला न उर्वी भवा तोकाय तनयाय संयोहा। विश्वानिनो दुर्गः जातवेदः सिन्धूननाव दुरीतान् पर्षि। अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविता तनूनाम्। पृतनाजिंसन्हि कुमानुगो अर्रोऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा क्षेमकरीणि तनुवं विप्रयस्वास्मव्यं च सौभगमायजस्वा। प्रत्नोषि कमीड्यो अध्वरेषु सनाच होता नव्यश्च सत्सि। स्वाञ्चाग्ने तनुवं विप्रयस्वास्मव्यं च सौभगमायजस्वा। गोभिर्जुषुट्टमय्यजो निषिक्तं तवीन्द्र विष्णोरनुसञ्चरे। नाकस्य पृष्ठमभिसंवसानो वैष्णवीलो इहमादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। ॐ जाटावेदसे सुनवां सोमं मराति यतो निदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धूं दुरितातज्ञग्निः। तामग्निवर्णान् तपसाक ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवी शरणमः प्रपद्ये। सुतरसि तरसे नमः। अग्ने त्वं पारया नव्योऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुला न उर्वी भवा तोकाय तनयाय संयोहा। विश्वानिनो दुर्गः जातवेदः सिन्धूननाव दुरीतान् पर्षि। अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविता तनूनाम्। पृतनाजिंसन्हि कुमानुगो अर्रोऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा क्षेमकरीणि तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्वा। प्रत्नोषि कमीड्यो अध्वरेषु सनाच होता नव्यश्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्वा। गोभिर्जुषुट्टमय्यजो निषिक्तं तवीन्द्र विष्णोरनुसञ्चरे। नाकस्य पृष्ठमभिसंवसानो वैष्णवीलो इहमादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। ॐ जाटावेदसे सुनवां सोमं मराति यतो निदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितातज्ञग्निः। तामग्निवर्णान् तपसाक ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवी शरणमहाप्रपद्ये। सुतरसि तरसे नमः। अग्ने स्वं पारया नव्योऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुला न उर्वी भवा तोकायतनयाय संयोः। विश्वानिनो दुर्गः जातवेदः सिन्धूननाव दुरीतान् पर्षि। अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविता तनूनाम्। पृतनाजिंसन्हि कुमानुगो अर्रोऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा क्षेमकरीणि तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्वा। प्रत्नोषि कमीड्यो अध्वरेषु सनाच होता नव्यश्च सत्सि। स्वाञ्चाग्ने तनुवं द्रयस्वास्मव्यं च सोभगमायजस्वा। गोभिर्जुषुट्टमय्यजो निषिक्तं तवीन्द्र विष्णोरनुसञ्चरे। नाकस्य पृष्ठमभिसंवसानो वैष्णवीलो इहमादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। ॐ जाटावेदसे सुनवां सोमं मराति यतो निदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितातज्ञग्निः। तामग्निवर्णान् तपसाक ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवी शरणमहाप्रपद्ये। सुतरसि तरसे नमः। अग्ने स्वं पारया नव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुला नौर्वी भवा तोकायतनयाय संयोहा। विश्वानिनो दुर्गः जातवेदः सिन्धूननाव दुरीतान् पर्षि। अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविता तनूनाम्। प्रीतनाजिंसन्हि कुमानुगो अर्रो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा क्षेमकरीणि तनुवं विप्रयस्वास्मव्यं च सोभगमायजस्वा। प्रत्नोषि कमीड्यो अद्वरेषु सनाच होता नव्यश्च सत्सि। स्वाञ्चाग्ने तनुवं द्रयस्वास्मव्यं च सोभगमायजस्वा। गोभिर्जुषुट्टमय्यजो निषिक्तं तवीन्द्र विष्णोरनुसञ्चरे। नाकस्य पृष्ठमभिसंवसानो वैष्णवीलो इहमादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो। तन्नो दुर्गिः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। ॐ जाटावेदसे सुनवां सोमं मराति यतो निदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितातज्ञग्निः। तामग्निवर्णान् तपसाक ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवी शरणमः प्रपद्ये। सुतरसि तरसे नमः। अग्ने स्वं पारया नव्योऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुला नौर्वी भवा तोकायतनयाय संयोहा। विश्वानिनो दुर्गः जातवेदः सिन्धूननाव दुरीतान् पर्षि। अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविता तनूनाम्। पृतनाजिंसन्हि कुमानुगो अर्रोऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा क्षेमकरीणि तनुवं विप्रयस्वास्मव्यं च सोभगमायजस्वा। प्रत्नोषि कमीड्यो अध्वरेषु सनाच होता नव्यश्च सत्सि। स्वाञ्चाग्ने तनुवं विप्रयस्वास्मव्यं च सोभगमायजस्वा। गोभिर्जुषुट्टमय्यजो निषिक्तं तवीन्द्र विष्णोरनुसञ्चरे। नाकस्य पृष्ठमभिसंवसानो वैष्णवीलो इहमादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः।